ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां सहायकाचार्यरूपेण नियुक्तोऽस्मि व्याकरणविभागे। तत्र व्याकरणशास्त्रम् अध्यापयामि। अद्य भवतां कृते तिङन्तप्रकरणे अस्य पाठस्य नाम वर्तते निच् सन् प्रकरणज्ञानम्। अत्र पाठे निच् प्रत्यय यदा विधीयते हेतुमति च इति सूत्रेण, अनन्तरं सन् प्रत्ययश्च यदा विधीयते तत्र ण्यन्तस्य सन्नन्तस्य च पुनः धातुसंज्ञा विधीयते सनाद्यन्ता धातवः इति सूत्रेण। ततः पुनः लडादि कार्यं कृत्वा पिपठिषति, चोरयति इत्यादि रीत्या रूपाणि सिद्ध्यन्ति। कस्मिन् कस्मिन् अर्थे तत्र के विशेषाः सन्ति एतत् सर्वं भवन्तः अस्मिन् पाठे पठिष्यन्ति। पूर्वतने पाठे भवद्भिः दशगण्यां पञ्चप्रकरणानि यानि वर्तन्ते तुदादिप्रकरणादारभ्य चुरादिपर्यन्तं तेषां विषये यथा ज्ञातमासीत्, तत्र अन्तिमे चुरादिगणे स्वार्थे णिच् विधीयते, स च स्वार्थे यः णिज्विहितः तस्मात् भिन्नः अयं णिज् भवति यत्र हेतुमति च णिच् इति। एवञ्च हेतुमति च इति यः णिज् विधीयते तत्र कस्मिन् अर्थे कथम् अस्य प्रक्रियादिकम् एतत् सर्वं विशेषरूपेण वयम् अत्र ज्ञास्यामः। एवञ्च पूर्वप्रकरणस्य अत्र एतावान् सम्बन्धः वर्तते, नाम प्रक्रिया यथा तत्र स्वार्थे णिजं विधाय ततः पुनः सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञा विहिता आसीत्, तद्वदत्रापि निच् प्रकरणे नाम ण्यन्तप्रकरणे हेतुमति च इति सूत्रेण निजं विधाय ण्यन्तस्य सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञां च विधाय ततः पुनः लडादिकार्याणि लटः स्थाने तिप् पुनः तत्र तत्तद्धातुविशेषकार्याणि क्रियन्ते। तदनुगुणं यानि रूपाणि सिद्ध्यन्ति तद्विषये अत्र पठिष्यामः। एवमेव सन्नन्तप्रकरणे सन् प्रत्ययः विधीयते धातोः, तत्र पुनः सन्नन्तस्यापि सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञां कृत्वा ततः लडादिकार्याणि धातुविशेषकार्याणि च कृत्वा पिपठिषति इत्यादि रूपाणि भवन्ति। तानि कथं सिद्ध्यन्ति तत्र विस्तारेण अस्मिन् पाठे वयं पठिष्यामः। अनया रीत्या निच् सन् प्रकरण ज्ञानम् इति अस्मिन् पाठे भवतां कृते विशिष्य विधीयते, तत् शृण्वन्तु। निच् प्रत्ययः त्रिधा विभक्तुं शक्यः। मुण्डमिश्र इत्यादि प्रातिपदिकेभ्यः विहितः, चुरादिगणे स्वार्थे उक्तः, हेतुमत्यर्थे विहितश्च। प्रक्रियायां प्रायः भेदः न भवति, किन्तु इदानीं वयं हेतुमत्यर्थे यः निच् प्रत्ययः उक्तः वर्तते तस्य विषये परिचयं कुर्मः। हेतुमति च इति सूत्रं वर्तते। तेन सूत्रेण हेतुमतः व्यापारे नाम प्रेषणादौ व्यापारे, प्रेषणादौ नाम प्रेरणादौ व्यापारे भृत्यादेः निकृष्टस्य प्रवर्तने वाच्ये धातोः निच् प्रत्ययः भवति। हेतुः अस्ति अस्मिन् इत्यर्थे हेतुमान् इति रूपम्। हेतुसंज्ञा विधायकं सूत्रं भवति, तत्प्रयोजको हेतुश्च। तच्छब्देन स्वतन्त्रः कर्ता इति सूत्रोपात्तः कर्ता अत्र परामर्श्यते। तस्य कर्तुः प्रयोजकः प्रेरकः व्यापारानुकूल व्यापारवान् यः सः हेतुरित्यर्थः। चकारात् कर्तृसंज्ञकश्च भवति, तस्य व्यापारे वाच्ये धातोः निच् प्रत्ययः विधीयते। उदाहरणार्थं देवदत्तः पचति तं यज्ञदत्तः प्रेरयति इत्यर्थे यज्ञदत्तः पाकानुकूल व्यापारानुकूल व्यापारं करोति इत्यर्थे अनेन सूत्रेण पच धातोः निच् प्रत्यये अनुबन्धलोपे निच् प्रत्ययस्य णित्वात् अत उपधाया इति सूत्रेण उपधाया वृद्धौ कृतायां पाचि इति जाते, ततः सनाद्यन्ता धातव इति सूत्रेण निजन्तस्य धातुसंज्ञायां निचश्च इति सूत्रेण कर्तृगामिनि क्रियाफले आत्मनेपदसंज्ञायां वर्तमाने लट् इति सूत्रेण लट्लकारे तिप्तझि इत्यादि सूत्रेण तप्रत्यये कृते कर्तरि शप् इति सूत्रेण कर्तृर्थे शपि पाचि अत इति स्थिते सार्वधातुकार्वधातुकयोः इति सूत्रेण धातोः गुणे अयादेशे च टीभागस्य एत्वे च कृते पाचयते इति रूपं सिद्ध्यति। अन्यत्र तु पाचयति इति रूपं परस्मैपदे। निचश्च इति सूत्रं किं बोधयति? क्रियाफलं कर्तृगामी चेत् आत्मनेपदम् इति, परगामी चेत् परस्मैपदं भवति इति। तत्र क्रियायां प्रयोजयति नाम प्रेरयति इति प्रयोजकः, तत्र प्रयोजक कर्म प्रयोज्यः
लुङ्लकारे विशेषाः बहवः वर्तन्ते, अतः अधुना तान् पश्यामः। तत्र भूधातोः निच् प्रत्ययान्तस्य लुङ्लकारे कृते लुङ् लङ् लङ्षु अडुदात्तः इति सूत्रेण अडागमे च कृते चिडिलुङ्गि इति सूत्रेण चिडिविकरणप्रत्यये तस्य स्थाने निश्रीदृसृभ्य कर्तरि चङ् इति सूत्रेण चङ् आदेशे अभू अत इति स्थिते चङ् इति सूत्रेण धातोः द्वित्वे अभू भू अत इति स्थिते सन्वन् लघुनि चङ् परे अनग्लोपे इति सूत्रेण चङ् परकस्य अभ्यासस्य सन्वद्भावे ओः पुयणज् परे इति सूत्रेण अकारात् पवर्ग यवरलवर्ण जकारेभ्य परस्य अभ्यास उकारस्य ईत्वे दीर्घोलगो इति सूत्रेण इकारस्य दीर्घे अभिभवति इति रूपम्। स्रवति शृणोति द्रवति प्रवति प्लवति चवतीनां वा इति एकम् अन्यत् सूत्रं वर्तते। एतेषाम् अभ्यासस्य उकारस्य उकारः विकल्पेन भवति अकारे परे धात्वक्षरे परे इति। उदाहरणम् असिस्रवत् असुस्रवत् इत्यादि। टुओष्वि गतिवृद्ध्यो इति धातोः हेतुमति च इति सूत्रेण निच् प्रत्यये कृते लुङ्लकारे परे विशेषः नौ च संश्चङ्गोः इति। तत्र चङ् प्रत्यये परे निच् प्रत्यये परे यः श्विः धातुः नाम चङ् परे नौ इति उक्तं खलु, तस्मात् चङ् परे निच् प्रत्यये यः श्वि धातुः तस्य सम्प्रसारणं विकल्पेन भवति अशूषवत् अशीश्वयत् इति रूपम्। अत्र श्वी धातोः लुङ्लकारे अडागमे अश्वी अत् इति स्थिते प्रकृतसूत्रेण सम्प्रसारणे अशु इ अत इति जाते पूर्वरूपे अशु अत इति जाते चङ्गि इति सूत्रेण धातोः द्वित्वे कृते अशुषु अत इति जाते सन्वन् लघुनि चङ् परे अनग्लोपे इति सूत्रेण अभ्यासस्य सन्वद्भावे दीर्घो लघो इति सूत्रेण अभ्यासस्य लघोः दीर्घे कृते अशुषु अत इति जाते अचिष्णु धातु भ्रुवां योर्यङ्गो इति सूत्रेण धातोः उवङ्गादेशे अशुषुवत् इति रूपं सिद्ध्यति। सम्प्रसारणाभावे तु अशिश्वयत् इति रूपम् इति। अत्र सन्वद्भावे सत्यपि न दीर्घः। रभेरशब्लिटोः इति अन्यदेकं सूत्रं। तेन सूत्रेण रभधातोः निच् प्रत्यये कृते लुङ्लकारे नुमागमः भवति अररम्भत् इति उदाहरणम्। एवं स्वापेश्चङ्गि इति सूत्रं। तेन सूत्रेण निजन्तस्य स्वब्धातोः लुङ्लकारे चङ् प्रत्यये कृते धातोः सम्प्रसारणं भवति। उदाहरणं भवति असुषुपत् इति। प्रक्रिया तु इत्थमस्ति। स्वप् धातोः लुङ्लकारे चङ् प्रत्यये परे अस्वप् अत् इति स्थिते प्रकृतसूत्रेण सम्प्रसारणे असुप् अत् इति जाते चङ्गि इति सूत्रेण धातोः द्वित्वे असु सुप् अत इति जाते सन्वद्भावे दीर्घो लघो इति सूत्रेण अभ्यासस्य दीर्घे असु सुप् अत इति जाते आदेशप्रत्ययो इति सूत्रेण धातोः आदेश अवयवस्य षत्वे असुषुपत् इति रूपं सिद्ध्यति। अधुना निच् प्रत्यये परे धातौ जाताः विशेषाः के इति पश्यामः। तत्र सूत्रमस्ति अर्तिरिः ब्लिरि क्नु यक्षमायातां पुङ्णौ इति। तत्र अर्ति इति रि धातोः ग्रहणम् एवञ्च रि ह्रि ब्लि रि क्नुयि क्ष्मायि आकारान्तानां धातूनां च पुगागमः भवति निच् प्रत्यये परे कित्वात् अन्तावयवः सः। एवञ्च उदाहरणमस्ति अर्पयति रेपयति इत्यादि। एवमेव शाश्छासाह्वा व्यावेपां युक् इति सूत्रेण तत्र युगागमः विधीयते। शोतनुकरणे इति धातुः शोच्छेदने शो अन्तःकर्मणि फेयस्पर्धायां शब्दे च व्ययसंवरणे इति धातूनां युग् इति आगमः भवति निच् प्रत्यये परे अयमपि कित्वात् अन्तावयवः। अत्र उदाहरणं भवति शाययति फाययति इत्यादि। शो धातोः आदे च उपदेशे अशिति इति सूत्रेण आकारादेशे च हेतुमति च इति सूत्रेण निच् प्रत्यये कृते प्रकृतसूत्रेण युगागमे कृते लडादिषु कृतेषु शाययति इत्यादीनि रूपाणि तत्र भवन्ति। एवं पातेर्नौ लुग् वक्तव्यः इति अन्यदेकं सूत्रं। तेन सूत्रेण पाधातोः निच् प्रत्यये लुगागमः भवति सः अन्तावयवः। उदाहरणं भवति अत्र पालयति। पारक्षणे इत्यस्मात् धातोः रक्षणक्रियायां प्रयोजके अर्थे हेतुमति च इति सूत्रेण निच् प्रत्यये पा इ इति स्थिते प्रकृतेन वार्तिकेन लुक् आगमे अनुबन्धलोपे कित्वात् धातोः अन्तावयवः भवति। तस्मात् पालि इति जाते तस्य धातुसंज्ञायां लडादिकार्येषु पालयति इति रूपम्। वो विधूनने जुक् यत् सूत्रं वर्तते अनेन सूत्रेण वा धातोः निच् प्रत्यये कृते जुगागमः क्रियते। विधूनने नाम कंपने इत्यर्थः।
अन्यस्मिन् अर्थे तु वा धातोः आकारान्तत्वात् पुगागमः एव सिद्ध्यति। वा धातोः हेतुमत्यर्थे णिच् प्रत्यये कम्पने अर्थे प्रकृतसूत्रेण जुगागमे कित्वात् अन्तावयवे वाजि इति जाते निजन्तत्वात् धातुसंज्ञायां लडादि कार्येषु कृतेषु वाजयति इति रूपम्। अन्यस्मिन् अर्थे तु वापयति केशान् इत्यादि रीत्या उदाहरणानि तत्र ज्ञातव्यानि। अनन्तरं लीलोर्नुग्लुकावन्यतरस्यां स्नेहनिपातने इति सूत्रमस्ति। ली धातोः नुगागमः ला धातोः लुगागमश्च भवति स्नेहनिपातने अर्थे स्नेहद्रवे इति। उदाहरणं नुगागमस्य उदाहरणं भवति विलीनयति, लुगागमस्य विलालयति इति। स्नेहद्रव भिन्ने अर्थे तु विभाषा लीयतेः इति सूत्रेण ली धातोः आकारान्तादेशः विधीयते। विलापयति इति रूपं तत्र सिद्ध्यति। ला धातोः आकारान्तत्वात् पुगागमे कृते विलापयति इत्यपि रूपं तत्र भवति। भी धातोः णिच् प्रत्यये कृते कश्चन विशेषः बिभेतेर्हेतुभये इति। अत्र भी धातोः यः एज्वर्णः तस्य आकारः भवति हेतुः प्रयोजकात् भयं चेत्। भीष्मयोः हेतुभये इति अन्यत् सूत्रं तत्र भीष्मिङ् धात्वोः प्रयोजकात् भये सति आत्मनेपदं भवति। उदाहरणं मुण्डो भापयते इत्यादि। भ्यो हेतुभयो शुक् इति सूत्रेण ईकारान्तस्य भी धातोः शुगागमः भवति निजन्ते प्रयोजकात् भयं चेत्। उदाहरणं भवति अत्र भीषयते। अनन्तरं नित्यं स्मयते इति एकं सूत्रं। स्मिङ् धातोः आत्मं भवति णिच् प्रत्यये परे। उदाहरणं स्मापयते इति। स्फायो वह इति अन्यदेकं सूत्रं। स्फायी इति धातोः प्रयोजकव्यापारे णिच् प्रत्यये कृते वकारः अन्तादेशः भवति स्फावयति इति तत्र उदाहरणमस्ति। एवं शदेरगतौ तः इति। शद धातोः णिच् प्रत्यये कृते तकारः अन्तादेशः भवति गतिभिन्ने अर्थे शातयति इत्यादिकम् उदाहरणं। गमनार्थे तु शादयति इति रूपं सिद्ध्यति। एवं रूहः पोऽन्यत्रस्याम् इति सूत्रं वर्तते। रूह धातोः पकारः अन्तादेशः विकल्पेन भवति णिच् प्रत्यये परे रोपयति रोहयति इत्यादीनि रूपाणि तत्र भवन्ति। अन्यत् सूत्रं वर्तते क्रीञ्जीणां नौ इति। क्रीञ्जीणां नौ इत्यत्र क्रीञ् ईङ् जी धातूनां ग्रहणम्। एवञ्च क्रीङ् ई जी धातूनां णिच् प्रत्यये परे आकारः अन्तादेशः भवति। ततः आकारान्तत्वात् अर्तिरीब्लिरीक्नु ईक्ष्मायातां पुङ्णौ इति सूत्रेण धातोः पुगागमे कृते क्रापयति अध्यापयति जापयति इत्यादीनि रूपाणि सिद्ध्यन्ति। सिद्ध्यतेरपारलौकिके इति सूत्रेण ऐह्यलौकिके अर्थे विद्यमानस्य शिध इति धातोः इकारस्य णिच् प्रत्यये परे आकारादेशः भवति। तेन साधयति निष्पादयति अन्नम् इत्यर्थः सिद्ध्यति। उदाहरणं च अन्नं साधयति नाम निष्पादयति इति। एवं प्रजने वीयतेः वी धातोः यज्वर्णस्य आकारः भवति णिच् प्रत्यये परे प्रजने प्रथमगर्भग्रहणे अर्थे गम्यमाने। एवञ्च वापयति वाययति वा गाः पुरो वातः गर्भं ग्राहयति इत्यर्थः। एवं रूपेण केचित् निजन्ताः निरूपिताः। अधुना सन् विषये किञ्चित् पश्यामः। एतावता निज्विषये ये विशेषाः आसन् तेषां विषये अस्माभिः दृष्टम्। अधुना सन् विषये ये विशेषाः सन्ति तत्र पश्यामः। सन् प्रत्ययः द्विविधः भवति, इच्छार्थकः स्वार्थिकश्च। स्वार्थिकः यथा गुप्तिच्किद्भ्यः सन् इति। तत्र मानबन्ध दान शान्भ्यो दीर्घश्च अभ्यासस्य इति सूत्रद्वयं गुपधातोः निन्दार्थे, तिजधातोः क्षमार्थे, कितधातोः व्याधप्रतिघाते अर्थे, मानधातोः जिज्ञासायां, बधधातोः चित्तविकारे अर्थे, दानधातोः ऋजुत्वे अर्थे, शानधातोः निशाने अर्थे च सन् प्रत्ययः भवति इति सूचयति। अत्र धातोः यो अर्थः स एव सन् प्रत्ययस्यापि इति ज्ञातव्यम्। एवमेव आशङ्कायां सन् वक्तव्यः। शङ्का विषयिणी या क्रिया तद्वृत्तेः धातोः सन् भवति इति तदर्थः। उदाहरणं श्वा मुमूर्षति, कूलं पिपतिषति इति अत्र आशङ्का विधीयते। प्रथमस्य उदाहरणं शङ्कितमरणो भवति इति अर्थः, द्वितीयस्य तु शङ्कितपतनं भवति इत्यर्थः। अधुना सन् प्रकरणे विशिष्य यत् सूत्रं नाम आरब्धं प्रथमं तदित्थमस्ति धातोः कर्मणः समानकर्तृकादिच्छायां वा इति। इच्छायाः श्रुतत्वात् तत्रैव धातोः कर्मत्वं वक्तव्यं, समानकर्तृकत्वमपि इच्छायां विवक्षितम् इति। एवं अतः सूत्रार्थ एवं निष्पद्यते। इशिकर्मणः ईशिणा एककर्तृकात् धातोः सन् प्रत्ययो वा स्यादिच्छायाम्।
एवञ्च इच्छासमानकर्तृकत्वे सति इच्छाकर्मीभूतो यो व्यापारः तद्वाचकधातोः इच्छायां सन् वा स्याद् इत्यर्थः फलति। अयं प्रत्ययः धातोः विहितः इत्यतः अर्धातुकसंज्ञकः, अतः सति योग्यतायाम् इडागमोऽपि भवति, निषेधे सति न भवति इति। उदाहरणमत्र भवति पिपठिषति। पिपठिषति इत्यत्र पठितुम् इच्छति इत्यर्थे इच्छाकर्मभूतात् पठधातोः सन् प्रत्यये कृते पठ् स इति जाते, तस्माद् आर्धातुकस्य यड्वलादेः इति सूत्रेण इडागमे सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञायां संज्ञङ्गोः इति सूत्रेण सन्नन्तस्य द्वित्वे पठ पठ इस इति जाते हलादिशेषे संज्ञतः इति सूत्रेण अभ्यास अकारस्य इकारे पिपठिस् इति जाते आदेशप्रत्यययोः इति सूत्रेण सकारस्य शकारे कृते पिपठिष इति जायते। लडादिकार्येषु कृतेषु पिपठिषति इति रूपं भवति। अत्र कर्मणः इति पदाभावे इच्छायां करणभूतात् धातोः सन् प्रत्ययः प्रवर्तेत गमनेन इच्छति इत्यादौ तद्वारणाय तद्ग्रहणम्। समानकर्तृकादिति पदाभावे तु इच्छायाः कर्मणः समानकर्तृकत्वे एव सन् स्यादिति नियमाभावात् शिष्याः पठन्तु इति गुरोरिच्छा इत्यत्रापि कदाचित् सन् स्यादिति तद्वारणार्थं समानकर्तृकादिति पदम्। वा इति पदग्रहणात् सन्नन्तस्य पक्षे वाक्यमपि भवितुमर्हति, तस्मात् गन्तुम् इच्छति जिगमिषति इति रूपद्वयमपि सिद्ध्यति। जिगमिषति इति वृत्तौ रूपं, गन्तुम् इच्छति इत्यादिकं तु वाक्यम्। एवं रुदविदमुषग्रही स्वपि प्रच्छसंश्च इति एकं सूत्रं वर्तते अत्र। तेन सूत्रेण रुदविदमुषग्रह स्वपप्रच्छ इति धातुभ्यः परस्य सन् प्रत्ययस्य कित्वं भवति। तेन अर्धधातुके परे पुगन्तलघूपतस्य च इति सूत्रेण गुणे प्राप्ते अनेन सूत्रेण तन्निषेधे रूपं भवति। रुरुदिशति विविदिशति इति। सनिग्रहगूहोश्च इति अन्यदेकं सूत्रं। ग्रहगूः धात्वोः उगन्ताच्च सन् प्रत्यये परे सन् प्रत्ययस्य इडागमः न भवति इत्यर्थः। जिघृक्षति इति रूपम्। एवं किरश्च पंचभ्यः किरश्च पंचभ्यः इति सूत्रेण कृ गृ दृङ् धृङ् प्रच्छ इति धातुभ्यः परः सन् इडागमं प्राप्नोति। पूर्वसूत्रेण इडागमस्य निषेधे प्राप्ते पुनः अनेन इडागमः विधीयते, तेन पिप्रच्छिषति इत्यादि रूपाणि तत्र सिद्ध्यन्ति। इको झल् इति सूत्रमन्यदेकं वर्तते। इगन्तात् धातोः परस्य झलादेः सन् प्रत्ययस्य कित्वं भवति। बुभूषति इत्यादि उदाहरणानि। भूधातुः इगन्तः उकारान्तः तथा उगन्तः, अतः सनिग्रहीगूहोश्च इति सूत्रेण उगन्तात् धातोः परस्य सनः इड् न भवति। अतः भूधातोः यः सन् सः झलादि, अतः अत्र सन् प्रत्ययस्य कित्वं भवति। तेन धातोः गुणादिकमपि न जायते। बुभूषति इति रूपं तस्मात् सिद्ध्यति। जी धातोः सन् प्रत्यये कृते तु जिगीषति इति रूपं सिद्ध्यति। अत्र धातोः सनि द्वित्वानन्तरं सन्लिटोर्जेः इति सूत्रेण अभ्यासात् परस्य धातोः कुत्वे अज्जनगमां सनि इति सूत्रेण धातोः दीर्घे च रूपमिदं सिद्ध्यति। हलन्ताच्च इति अन्यदेकं सूत्रम् अस्मिन्नेव प्रकरणे अग्रे। इक्समीपे यस्य हलः तादृशात् धातोः परः झलादिसन् किद्भवति इति अर्थः। जुगुक्षति इति रूपम्। अत्र प्रक्रिया ग्रहधातुः गकारोत्तरं यः उकारः वर्तते सः इग्वर्णः, तत्समीपः हल् हकारः, अतः अत्र सन् किद्वर्तते। गुहस इति स्थिते द्वित्वे अभ्यासकार्येषु च कृतेषु जू गुहुस इति जाते सनि ग्रहगुहोश्च इति सूत्रेण गुहु धातोः परस्य सन् प्रत्ययस्य इडागमः न भवति इति निषेधः। ततः होडः इति सूत्रेण धातोः हकारस्य ढकारे भष्भावे च जुगुढु स इति जाते षडोक्कस्य इति सूत्रेण ढकारस्य ककार सकारस्य प्रत्यावयवात् षत्वे जुगुक्ष इति सन्नन्तं रूपं। ततः धातुसंज्ञायां लडादिकार्येषु जुगुक्षति इति रूपं सिद्ध्यति। सनि च इति सूत्रेण इण् धातोः गमि आदेशः भवति। सन् प्रत्यये बोधनार्थभिन्ने अर्थे तेन जिगमीषति इति रूपं सिद्ध्यति। इङ्गश्च इङ् धातोः गाङ्गादेशः भवति। सन् प्रत्यये परे अधिजिगांसते इति रूपम्। अनन्तरम् आप्ज्ञपृधामीत इति सूत्रेण आप्ज्ञपृध् इति धातूनाम् इकारः भवति सन् प्रत्यये परे। उदाहरणं भवति ईप्सति इति, आप्तुमिच्छति इति। तत्र आप् धातोः सन् प्रत्यये कृते आप्स इति स्थिते द्वित्वे अत्र लोपोऽभ्यासस्य इति सूत्रेण पूर्वसूत्रचतुष्टयविषये अभ्यासलोपः भवति इत्यतः अभ्यासलोपे कृते प्रकृतसूत्रेण धातोः आकारस्य स्थाने ईकारे च रूपम्। एवं सनि मीमा घूरभलभ शकपदपदाम अच ईस् इति सूत्रेण मीमा घूदाधा रभलभ शक पदपद इति धातूनां यः अच्
तस्य इस् इति आदेशः भवति, अभ्यासलोपश्च भवति। मित्सति, दित्सति, धित्सति, रिप्सति, लिप्सति, पित्सति इत्यादीनि उदाहरणानि। अत्तुमिच्छति इत्यस्मिन् अर्थे जिगत्सति इति रूपं भवति। अनन्तरम् अत्र कश्चन विशेषः उक्तः अन्ते, शेषिकान् मतवर्थियः शेषिको मतुवर्थिकः सरूपप्रत्ययो नेष्टः सन्नन्तान्न सनिष्यते इति। इदं धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रे पठितं श्लोकवार्तिकं। शैषिकात् स्वरूपः शैषिकप्रत्ययः न भवति, मत्वर्थीयात् स्वरूपः मत्वर्थीयः न भवति। शेषे इत्यधिकार पठितः शैषिकः इत्युच्यते। शालायां भवः इत्यर्थे वृद्धाच्च इति सूत्रेण छप्रत्यये शालीय इति रूपं। तस्मात् पुनः शालीये भव इति भवार्थे पुनरपि शालीय शब्दात् छप्रत्ययः नैव भवति। धनी अस्य अस्ति इत्यर्थे धनी शब्दात् इनि प्रत्ययस्तु न भवति। तादृशस्थलेषु वाक्यप्रयोग एव शरणं। तथा सन्नन्तात् पुनः सन्न भवति इति। अत्रापि स्वरूप इत्यस्य पदस्य अन्वयः भवति, तस्य अयम् आशयः। यथा शैषिकात् प्रत्ययात् शैषिकप्रत्ययः न भवति, शालीये भव इति वाक्यमेव, तथा इच्छासन्नन्तात् इच्छासन् प्रत्ययः पुनः न भवति। यथा जिगमिषितुम् इच्छति इति वाक्यमेव, स्वार्थसन्नन्तात् तु इच्छासन् भवत्येव, जुगुप्सिषते मीमांसिषते इति। अत्र एवं रूपेण सन् प्रत्ययः संक्षेपेण निरूपितः। तथा कण्ड्वादय धातवः केचिद् वर्तन्ते। कण्ड्वादिभ्यो यक् इति सूत्रं, तेन सूत्रेण कण्ड्वादिभ्यः धातुभ्यः यक् प्रत्ययः भवति स्वार्थे। एते द्विधा वर्तन्ते, धातवः प्रातिपदिकानि च। तत्र ये धातवः वर्तन्ते ततः एव स्वार्थे यक् प्रत्ययः भवति। धातोरेका च हलादे क्रियासमभिहारे इति सूत्रात् धातोरिति पदमत्र अनुवर्तते। अत्र कण्डूय गात्र विघर्षणे इति धातुः अस्य ञित्वात् स्वरित इतः कर्तृभिप्राये क्रियाफले इति सूत्रेण आत्मनेपदसंज्ञा, परगामिनि क्रियाफले तु परस्मैपदसंज्ञा च भवति। कण्डूयते कण्डूयति इति रूपम्। आकृतिगणः अयम्। अनन्तरम् एतेभ्यः धातुभ्यः यः सन् विधीयते तत्र विशेषाः। कण्ड्वादिभ्यो यक् इति, कण्ड्वादिभ्यः धातुभ्यः यक् भवति स्वार्थे इति। कण्डूय इति यक् प्रत्यय विशिष्टः धातुः, ततः कण्डूयनम् इच्छति इत्यर्थे धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रेण सन् प्रत्ययः। कण्डूयिस् इति सन्नन्तं रूपं, संयङ्गोः इति सूत्रेण द्वित्वं करणीयं। कस्य इति प्रश्ने एकाचो द्वे प्रथमस्य इति नियमात् प्रथमस्य एकाच् खण्डस्य द्वित्वं प्राप्तं, किन्तु कण्ड्वादेः तृतीयस्य इति वाच्यम् इति वार्तिकात् तृतीयस्य एकाचः द्वित्वम् इति वार्तिकवचनात् यी इत्यस्य तृतीयस्य एकाचः एव द्वित्वं भवति। तेन कण्डू यी स इति जातं। सन् प्रत्ययावयवस्य सकारस्य आदेशप्रत्यययोः इति सूत्रेण शकारे कण्डू यी श इति जाते सनाद्यन्तः धातवः इति सूत्रेण धातुसंज्ञायां लडादिकार्येषु कृतेषु कण्डू यीषति इति रूपं जायते। एवमेव असु उपतापे इति कण्ड्वादि अजादिधातोरपि तृतीय एकाच एव द्वित्वम् इति व्यवस्था, न तु अजादेर्द्वितीयस्य इति सूत्रेण उक्तस्य द्वितीय एकाच्भागस्य इति नियमः। तेन असु यीषति इत्यादि रूपं भवति। तथैव नामधातोरपि सन् प्रत्यय व्यवस्था वर्तते। क्यजन्तात् सन्, यथा पुत्रीयितुमिच्छति इत्यर्थे पुत्रीय इति धातोः कर्मण समानकर्तृकादिच्छायां वा इति सूत्रेण सन् प्रत्यये कृते पुत्रीयस इति जाते इडागमे पुत्रीयिस इति स्थिते संयङ्गोः इति सूत्रेण द्वित्वे कृते प्रथमस्य एकाचः द्वित्वे प्राप्ते यथेष्टं नामधातुषु इति वार्तिकमुक्तं। तस्य अयमाशयः एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य इति च यः नियमः द्वित्वविषये कल्पितः, सः नियमः नामधातुविषये न प्रवर्तते। तेन पुपुत्रीयिष पुतित्रीयिष पुत्रीयिष इति सन्नन्तं रूपत्रयं तस्य धातुसंज्ञायां लडादिकार्येषु कृतेषु पुपुत्रीयिषति इत्यादि रूपाणि सिद्ध्यन्ति। अजादिधातुश्चेत् तत्र नामधातोः आद्येतरस्य एकाचः द्वित्वं भवति। अश्वमिच्छति आत्मनः इत्यर्थे अश्वीय इति क्यजन्तः धातुः, तस्मात् धातोः अश्वीयितुम् इच्छति इत्यर्थे सन् प्रत्यये अशिश्वीयिषति अश्वीयिषति इति रूपम्। अनया रीत्या एतावता अस्माभिः सन् प्रत्ययः कस्मात् विधीयते, स्वार्थे सन् भवति, ततः इच्छा सन् भवति, एतत् सर्वं निरूपितम्। अधुना एतावता सन् प्रत्यय विषयेपि उक्तमस्ति। इतः परम् अस्मिन् पाठे ये विषयाः भवद्भिः अधीताः तेषां बिन्दुरूपेण सारः कथ्यते। तदित्थं प्रकरणस्य आरम्भे सूचितमासीत् यद् निच् सन् प्रकरण ज्ञानम् इति पाठस्य नाम। तत्र निच् सन् प्रकरण ज्ञानम् इत्युक्ते निच् विषये सन् विषये च अत्र विशेषाः के सन्ति
तत्र धात्वन्तर्गतकार्याणि कानि वर्तन्ते तानि विशेषरूपेण उक्तानि वर्तन्ते तानि अत्र सूचितानि। एवञ्च आदौ निच् प्रत्ययविषये अस्माभिः पठितं। तत्र निच् प्रत्यये कः विशेषः इत्युक्ते प्रथमतया इदं सूचितमासीत् मया, तत्र निच् प्रत्ययः त्रिधा विभक्तुं शक्यः। तत्र मुण्डमिश्र इत्यादि प्रातिपदिकेभ्यः विहितः निच्, ततः हेतुमति निच्, अनन्तरं स्वार्थे निच् इति। स्वार्थे यः निच् भवति स तु सत्यापपाशरूपवीणतुलश्लोक इति चुरादिगणे यत् सूत्रं वर्तते तेन स्वार्थे निच् विधीयते। तद्विषये पूर्वस्मिन्नेव पाठे भवद्भिः अधीतमासीत् विस्तरेण, अतः तद्विषये अत्र पुनः नोक्तम्। अत्र तु अस्माभिः हेतुमति च इति सूत्रेण यः निज् विधीयते विशिष्य, तद्विषये अत्र पाठः कृतः। तत्र तावत् तत्प्रयोजको हेतुश्च इति सूत्रेण हेतुसंज्ञा विहिता। तत्र तत्शब्देन कर्तुः परामर्शः क्रियते, स्वतन्त्रः कर्ता इति सूत्रात्। एवञ्च तत्प्रयोजक नाम कर्तुः प्रयोजकः यः भवति तस्य हेतुसंज्ञा भवति। तस्य हेतुसंज्ञायां सत्यां हेतुमति च इति सूत्रेण, हेतुमति इत्युक्ते हेतुः अस्य अस्ति इति हेतुमान् तस्मिन् हेतुमति इति। एवञ्च प्रयोजकव्यापारे इत्यादि रीत्या अयमर्थः तत्र सम्पन्नः। तस्माद् हेतुमति च इति सूत्रेण निच् प्रत्ययः य विधीयते तस्य अयमर्थः, नाम यः कश्चन व्यापारः वर्तते तदनुकूलः व्यापारः येन विधीयते तस्मिन्नर्थे अयं निज् भवति। यथा पाचयति इत्यत्र विक्लत्यनुकूलव्यापारः एकः शुद्धकर्ता यः वर्तते तदधीनः, पुनः सः शुद्धकर्ता अन्याधीनः वर्तते। यथा देवदत्तः विष्णुमित्रेण पाचयति इति। देवदत्तः विष्णुमित्रेण पाचयति इत्यत्र देवदत्तः पाचयति, विष्णुमित्रः पचति। एवञ्च विष्णुमित्रगतपाकानुकूलव्यापारः यः वर्तते तदनुकूलः व्यापारः देवदत्ते वर्तते। तस्मात् विक्लित्यनुकूलव्यापारानुकूलव्यापारवान् देवदत्तः इत्यर्थः सम्पद्यते। अस्मिन्नेव अर्थे अत्र निच् प्रत्ययः विधीयते इति तत्र विस्तरेण निरूपितं। तत्र यानि रूपाणि विशिष्य पुनः तत्र कानि कानि अंतर्गतकार्याणि नाम धातोः विशेषरूपेण कार्याणि, यथा अर्ति रीब्लि रीक्नु यक्षमायातां पुङ्णौ इति पुगागमः, अनन्तरं युगागमविषये तत्सर्वं विस्तरेण निरूपितं। ततः परं सन् प्रकरणे अस्माभिः ये विशेषाः आसन् तद्विषये किञ्चित् ज्ञातं। तत्र सन् प्रकरणे धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रं मुख्यमस्ति। गुप्तिच्किद्भ्यः सन् इति सूत्रेण स्वार्थे सन् विधीयते जुगुप्सते इत्यादि स्थलेषु। तत्र धातोः यावान् अर्थः वर्तते तावानेव अर्थः प्रत्ययेणापि उच्यते इति कृत्वा स्वार्थे अयं सन् विधीयते। धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन विधीयमानः सन् तु इच्छार्थे भवति। एवञ्च इच्छार्थे इत्युक्ते समानकर्तृकादेव भवति इत्यपि तत्र ज्ञातव्यम्, ईशिकर्मणः इति। एवञ्च पठितुमिच्छति इति तत्र उदाहरणम् अस्माभिः उक्तं, नाम पठितुमिच्छति पिपठिष्यति। पिपठिष्यति इत्यत्र इदं वृत्तिवाक्यम्, अतः वा इति ग्रहणं सूत्रे कृतमस्ति धातोः कर्मणः समानकर्तृकाद् इच्छायां वा इति। एवञ्च वा इति ग्रहणेन वाक्यमपि फलति पठितुमिच्छति इति। अनन्तरं वृत्तिवाक्यमपि नाम वृत्तिरपि भवति पिपठिष्यति इति। अत्र इदं ज्ञातव्यं समानकर्तृकादिति कथनात् एकस्मादेव कर्तुः इच्छा स्यात्, नाम एकस्मादेव कर्तुः इच्छायां सति तत्र धातोः सन् प्रत्ययः भवति। यथा गुरुः इच्छति शिष्याः पठन्तु इति। वस्तुतः अत्र इच्छा तावत् गुरुनिष्ठा वर्तते, शिष्याः पठन्तु इति पठनक्रिया तु तदधीना। एवञ्च ईशिकर्मणः धातोः इति यदुक्तं तस्मादत्र यदि गुरुः इच्छति शिष्याः पठन्तु, पठनक्रिया तु अन्यत्र वर्तते, ईशिक्रिया तावत् अन्यत्र वर्तते इति कृत्वा अत्र सन् प्रत्ययः नैव भवति। यदा तु रामः पठितुम् इच्छति इति रामनिष्ठैव इच्छा वर्तते, रामनिष्ठैव पठनक्रियापि सूच्यते, तदानीम् अयं प्रत्ययः तत्र सिद्ध्यति सन् प्रत्ययः। ततः कण्ड्वादिभ्यो यग् इत्यादि कण्ड्वादिगणे केचन धातवः तत्रापि पुनः सन् विधीयते। तत्र कण्डूयीषति इत्यादि रूपाणि सिद्ध्यन्ति, नामधातोः अपि सन् भवति। तद्विषये अपि नाम पुत्रीयितुम् इच्छति इत्यादि रीत्या पुपुत्रीषति एतत् सर्वं यद्यत् तत्र विशेषादिकमुक्तमस्ति तस्य सर्वस्यापि विषये भवद्भिः विस्तरेण ज्ञातमस्ति। शुभं भवतु, धन्यवादः।